कामाक्षि देव्यम्ब तवार्द्रदृष्ट्या मूकस्वयं कवि यथासीत् तथा कुरु त्वं परमेश जाये त्वत्पादमूले प्रणतं दयार्द्रे। उत्तिष्ठोत्तिष्ठ वरदे उत्तिष्ठ जगदीश्वरे उत्तिष्ठ जगदाधारे त्रैलोक्यं मङ्गलं कुरु। शृणोषि कश्चिद्ध्वनिरुत्थितोऽयम् मृदङ्गभेरीपटहानकानाम् वेदध्वनिं शिक्षितभूसुराणाम् शृणोषि भद्रे कुरु सुप्रभातम्। शृणोषि भद्रे ननु शङ्खघोषम् वैतालिकानाम् मधुरम् च गानम् शृणोषि मातपिककुक्कुटानाम् ध्वनिं प्रभाते कुरु सुप्रभातम्। मातर्निरीक्ष्य वदनं भगवान् शशाङ्को लज्जान्वितः स्वयमहो निलयं प्रविष्टः। द्रष्टुं त्वदीयवदनं भगवान् दिनेशो ध्यायाति देवि सदनं कुरु सुप्रभातम्। पश्याम्ब केचिद्धृतपूर्णकुम्भाः केचिद्दयार्द्रे धृतपुष्पमालाः काचिच्छुभाङ्ग्यो ननुवाद्यहस्ताः तिष्ठन्ति तेषां कुरु सुप्रभातम्। भेरी मृदङ्गपणवानकवाद्यहस्ताः स्तोतुं महेश दयिते स्तुतिपाठकास्त्वा तिष्ठन्ति देवि समयं तव काङ्क्षमाणा ह्युत्तिष्ठ दिव्यशयनात् कुरु सुप्रभातम्। मातर्निरीक्ष्य वदनं भगवान् त्वदीयम् नैवोत्थितः शशिधिया शयितस्तवाङ्के सम्बोधयाशु गिरिजे विमलं प्रभातम् जातं महेश दयिते कुरु सुप्रभातम्। अन्तश्चरन्त्यास्तव भूषणानाम् झल् झल् ध्वनिं नूपुरकङ्कणानाम् श्रुत्वा प्रभाते तव दर्शनार्थी द्वारि स्थितोऽहं कुरु सुप्रभातम्। वाणी पुस्तकमम्बिके गिरिसुते पद्मानि पद्मासना रम्भा त्वं वरडम्बरं गिरिसुता गङ्गा च गङ्गाजलम् काली ताळयुगं मृदङ्गयुगलं वृन्दा च नन्दा तथा नीला निर्मलदर्पणधृतवती तासां प्रभातं शुभम्। उत्थाय देवि शयनाद् भगवान् पुरारिः स्नातुं प्रयाति गिरिजे सुरलोकनद्याम् नैको हि गन्तुमनघे रमते दयार्द्रे ह्युत्तिष्ठ देवि शयनात् कुरु सुप्रभातम्। पश्याम्ब केचित् फलपुष्पहस्ताः केचित् पुराणानि पठन्ति मातः पठन्ति वेदान् भगवस्तवाग्रे तेषां जनानां कुरु सुप्रभातम्। लावण्यशेवधिमवेक्ष्य चिरं त्वदीयम् कन्दर्पदर्पदळनोऽपि वशङ्गतस्ते कामारिचुम्बितकपोलयुगं त्वदीयम् द्रष्टुं स्थिताः वयमये कुरु सुप्रभातम्। गाङ्गेयतोऽयमवगाह्य मुनीश्वरास्त्वाम् गङ्गाजलैः स्नपयितुम् बहवो घटांश्च धृत्वा शिरस्सु भवतीमभिकाङ्क्षमाणाः द्वारि स्थिता हि वरदे कुरु सुप्रभातम्। मन्दारकुन्दकुसुमैरपि जातिपुष्पैः मालाकृता विरचितानि मनोहराणि। माल्यानि दिव्यपदयोरपि दातुमम्ब तिष्ठन्ति देवि मुनयः कुरु सुप्रभातम्। काञ्चीकलापपरिरम्भनितम्बबिम्बम् काश्मीरचन्दनविलेपितकण्ठदेशम् कामेश चुम्बितकपालमुदारनासाम् द्रष्टुं स्थिताः वयमये कुरु सुप्रभातम्। मन्दस्मितम् विमलचारु विशालनेत्रम् कण्ठस्थलम् कमलकोमलगर्भगौरम् चक्राङ्कितम् च युगलम् पदयोर्मृगाक्षी द्रष्टुं स्थिताः वयमये कुरु सुप्रभातम्। मन्दस्मितम् त्रिपुरनाशकरम् पुरारेः कामेश्वर प्रणयकोपहरम् स्मितम् ते मन्दस्मितम् विपुलहासमवेक्षितुम् ते मातस्थिताः वयमये कुरु सुप्रभातम्। माता शिशूनाम् परिरक्षणार्थम् न चैव निद्रावशमेति लोके मातात्रयाणाम् जगताम् गतिस्त्वम् सदा विनिद्रा कुरु सुप्रभातम्। मातर्मुरारिकमलासनवन्दिताङ्घ्र्याः हृद्यानि दिव्यमधुराणि मनोहराणि श्रोतुम् तवाम्ब वचनानि शुभप्रदानि द्वारि स्थिताः वयमये कुरु सुप्रभातम्। दिगम्बरो ब्रह्मकपालपाणिः विकीर्णकेशफणिवेष्टिताङ्गः तथापि मातस्तव देवि सङ्गात् महेश्वरो भूत् कुरु सुप्रभातम्। अयितु जननि दत्तस्तन्यपानेन देवी द्रविडशिशुरभूद्वैज्ञानसम्बन्धमूर्तिः द्रविडतनय भुक्तक्षीरशेषम् भवानि वितरसि यदि मातः सुप्रभातम् भवेन्मे। जननि तव कुमारस्तन्यपानप्रभावात् शिशुरपि तव भर्तुः कर्णमूले भवानि प्रणवपदविशेषम् बोधयामास देवी यदि मयि च कृपा ते सुप्रभातम् भवेन्मे। त्वम् विश्वनाथस्य विशालनेत्रा हालास्य नाथस्य नु मीननेत्रा एकाम्रनाथस्य नु कामनेत्रा कामेश जाये कुरु सुप्रभातम्। श्रीचन्द्रशेखर गुरुर्भगवान् शरण्ये श्रीचन्द्रशेखर गुरुर्भगवान् शरण्ये श्रीचन्द्रशेखर गुरुर्भगवान् शरण्ये त्वत्पादभक्तिभरितफलपुष्पपाणिः एकाम्रनाथ दयिते तव दर्शनार्थी तिष्ठत्ययं यतिवरो मम सुप्रभातम्। एकाम्रनाथ दयिते ननु कामपीठे सम्पूजितासि वरदे गुरुशङ्करेण श्रीशङ्करादिगुरुवर्य समर्चिताङ्घ्रिम् द्रष्टुं स्थिताः वयमये कुरु सुप्रभातम्। दुरितशमनदक्षौ मृत्युसन्त्रासदक्षौ शरणमुपगतानाम् मुक्तिदौ ज्ञानदौ तौ अभयवरदहस्तौ द्रष्टुमम्ब स्थितोऽहम् त्रिपुरदळनजाये सुप्रभातम् ममार्ये। मातस्त्वदीयचरणौ हरिपद्मजाद्यैः वन्द्यम् रथाङ्गसरसीरुहशङ्खचिह्नम् द्रष्टुम् च योगिजनमानसराजहंसम् द्वारि स्थितोऽस्मि वरदे कुरु सुप्रभातम्। पश्यन्तु केचिद्वदनम् त्वदीयम् स्तुवन्तु कल्याणगुणांस्तवान्ये। नमन्तु पादाब्जयुगम् त्वदीयाः द्वारि स्थितानाम् कुरु सुप्रभातम्। केचित् सुमेरोः तुङ्गे केचिद्मणिद्वीपवरे विशाले पश्यन्तु केचित् त्वमृताब्धिमध्ये पश्याम्यहम् त्वामिह सुप्रभातम्। शम्भोर्वामाङ्कसंस्थाम् शशिनिभवदनाम् नीलपद्मायताक्षी श्यामाङ्गाम् चारुहासाम् निबिडतरकुचा पक्वबिम्बाधरोष्टीम् कामाक्षीम् कामदात्रीम् कुटिलकचभराम् भूषणैर्भूषिताङ्गीम् पश्यामः सुप्रभाते प्रणतजनिमताम् अद्य नः सुप्रभातम्। कामप्रदा कल्पतरुर्विभासि नान्या गतिर्मेननु चातकोऽहम् वर्षस्य मोघः कनकाम्बुधाराः काश्चित्तु धाराः मयि कल्पयाशु। त्रिलोचनप्रियाम् वन्दे वन्दे त्रिपुरसुन्दरीम् त्रिलोकनायिकाम् वन्दे सुप्रभातम् ममाम्बिके। कामाक्षि देव्यम्ब तवार्धदृष्ट्या कृतम् मयेदम् खलु सुप्रभातम्। सद्यः फलम् मे सुखमम्ब लब्धम् तथा च मे दुःखदशा गता हि। ये वा प्रभाते पुरतस्तवार्ये पठन्ति भक्त्या ननु सुप्रभातम् शृण्वन्ति ये वा त्वयि बद्धचित्ताः तेषाम् प्रभातम् कुरु सुप्रभातम्।